पादवेश्वरसाम्पसदाचमायन महाकृतस्नानं समर्पयामि कृतस्नानान्ते शुद्धोदकस्नानं तमन् शुद्धाङ्गात्मनीयं जलं समर्पयामि मधुपाता रेताय ते मधुचरं ते सिन्धवः माध्वेर्नः सन्तोकदेः मधुनकमुतो मधुमत्पार्थिवको रजः मधुजोरसुनः साम्बसराजवायन् मा मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पया शुद्धाङ्गात्मनीयं जलं समर्पयामि अपाघोरसमुद्वार शान्तको समाहितां मा स्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलं समर्पयामि शरद्वदेमपि अन्ते ततो ततः शरद्वदे तु पञ्चदासो देशे भवकरितानि शून्यताञ्च मे पयच मे रस च मे कृताञ्च मे मनु च मे सखि च मे समीति च मे क्रीडि च मे पिट च मे दैताञ्च मौत्रियाञ्च मे धनेन कल्पान् पार्थिवेश्वर साम्बसराजवायन् महापञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलम् सपरदिनो विधायो साम्बसराजवायन् महाविजयोदकस्नानं समर्पयामि विजयोदकस्नानान्ते पतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते सज्ञाजोरिम्बरिपर्य ताम्बसराजवायन् महागर्भोदकस्नानं समर्पयामि गर्भोदकस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गात्मनीयं जलं समर्पयामि जाः फलिनिर्जा अपरा अपुपाजा च पुपिणीः बृहस्पतिप्रदूतातानो मोञ्चान्तको हसः भगवते श्रीपातिवेश्वरताम्बसराजवाय नमः फलोदकस्नानं समर्पयामि फलोदकस्नानान्ते स्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलं समर्पयामि त्यायुखं जमे कुत्यायुकान्तो अतो चायुकम् भगवते श्रीपार्थिवेश्वर ताम्बसराजवायन् महाभस्मोदकस्नानं समर्पयामि भस्मोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धाङ्गात्मनीयम् साम्बसदाशिवायन् मा पुष्पोदकस्नानं समर्पयामि पुष्पोदकस्नानान्ते शुद्धोदकस्नानं जल है स्लोली बालाजी Thank you.
वालो मणिवाल अश्विना चेता थोड़ा सा आगे करो टेबुल श्यामा अवलिता रौद्रा அந்த பெட்டி உள்ள இருக்கு.